दत्तम त ओटाधर पांडुरंगम शूलहस्तपाधी सर्वोकहर दिव दत्तात्रेय भजे ओ जटाधर पांडुरंगम शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिनि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमं सर्वरोगहरं देवं दत्तात्रेय महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि दिनि सर्वरोग हरं देवं दत्तात्रेयं महं भजये ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि दिनि सर्वरोगहरं देवं दत्तात्रेय महं चटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयमहं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं देवं दत्तात्रेयमहं भजे ॐ ओ... जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो ओ... जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिन् सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोकहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दीनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दीनि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं भजे जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ चटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ओ चटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे। ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिनि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ॐ ओ... जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ... जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दीनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि. सर्वरोगहरं देवं दत्तात्रेयं महं भजे. ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोकं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओम् जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दीनि सर्वरोगहरं देवं दत्तात्रेयं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजये ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं दीनं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजये जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोग देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि दीनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि दिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजये ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे हो जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधि सर्वरोगहरं देवं दत्तात्रेय महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं हरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोक देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोकहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वगहरं देवं दत्तात्रेयमहं भजे